मित्राणि, नमो नमः। संस्कृतभारत्या सञ्चाल्यमानायाम् अभ्यासशृङ्खलायां कालबोधिनी इति पुस्तकस्य अभ्यासं वयं कुर्वन्तः आस्म। इदानीम् अग्रिमम् अभ्यासं कुर्मः। एतम् अनुच्छेदं पठन्तु। अहो लोकयानम् आगतवत्, तत् स्थानके स्थितवत्, ततः मम मित्रम् अवतीर्णवत्। तदा एव समीपस्थात् वृक्षात् एकं फलं पतितवत्, तद् दृष्ट्वा मित्रस्य नेत्रं स्फुरितवत्। अत्र भूतकृदन्तस्य तन्नाम क्तवतु प्रत्ययान्तस्य एकवचनरूपाणि नपुंसकलिङ्गे प्रयुक्तानि सन्ति। एकवचनरूपस्य अन्ते सर्वत्रापि वत् इति भवति, यथा आगतवत्, स्थितवत् इत्येवम्। इदानीं वयम् एतद्विषये अग्रिमम् अभ्यासं कुर्मः। उदाहरणं दृष्ट्वा एतेषां लट् लकाररूपाणां क्तवतु प्रत्ययान्तरूपाणि नपुंसकलिङ्गे लिखन्तु। यथा गच्छति, गतवत्, पतति, पतितवत्, भ्रमति, भ्रमितवत्, धावति, धावितवत्, चलति, चलितवत्, सञ्चरति, सञ्चरितवत्, अटति, अटितवत्, आगच्छति, आगतवत्, अनुधावति, अनुधावितवत्, अनुसरति, अनुसृतवत्, अनुगच्छति। अनुगतवत्। भूतकृदन्तस्य तन्नाम क्तवतु प्रत्ययान्तस्य बहुवचनरूपेषु नपुंसकलिङ्गे अन्ते वन्ति इति भवति। उदाहरणं दृष्ट्वा एतेषां बहुवचनरूपाणि लिखन्तु। यथा गतवत्, गतवन्ति, पतितवत्, पतितवन्ति, भ्रमितवत्, भ्रमितवन्ति, धावितवत्, धावितवन्ति, चलितवत्, चलितवन्ति, सञ्चरितवत्, सञ्चरितवन्ति, अटितवत्, अटितवन्ति, आगतवत्, आगतवन्ति, अनुधावितवत्, अनुधावितवन्ति, अनुसृतवत्, अनुसृतवन्ति, अनुगतवत्। अनुगतवन्ति। इदानीम् अग्रिमम् अभ्यासं कुर्मः। उदाहरणं दृष्ट्वा लट् लकाररूपस्य क्तवतु प्रत्ययान्तरूपं लिखन्तु। यथा वाहनं गच्छति, वाहनं गतवत्, पुष्पं विकसति, पुष्पं विकसितवत्, मित्रम् आगच्छति, मित्रम् आगतवत्, पुस्तकं पतति, पुस्तकं पतितवत्, सैन्यं धावति, सैन्यं धावितवत्, सस्यं तिष्ठति, सस्यं स्थितवत्, नेत्रं स्फुरति, नेत्रं स्फुरितवत्, शिरः भ्रमति, शिरः भ्रमितवत्, नक्षत्रं विलसति, नक्षत्रं विलसितवत्, भवनं कम्पते, भवनं कम्पितवत्, कार्यं फलति, कार्यं फलितवत्। अत्र एका विशेषसूचना अस्ति। नपुंसकलिङ्गे क्तवतु प्रत्ययान्तानां स्थाने क्तप्रत्ययान्तानां प्रयोगः सरलः भवति।
यथा वाहनं गतवत् गतवत् इति क्तवतु प्रत्ययान्तं रूपं तस्मिन् स्थाने वाहनं गतं गतम् इति क्तप्रत्ययान्तं रूपम् एतस्य प्रयोगः सरलः बहुवचने वाहनानि गतवन्ति इत्यस्मिन् स्थाने वाहनानि गतानि इति प्रयोगः सरलः भवति अग्रे आत्मनेपदिनां क्तवतु रूपाणि परस्मैपदिनाम् इव भवन्ति अतः लङ्लकाररूपाणाम् अपेक्षया क्तवतु रूपाणां प्रयोगः सरलः रूपाणि एवं भवन्ति वन्दते वन्दितवान् वन्दितवती भाषते भाषितवान् भाषितवती स्पन्दते स्पन्दितवान् स्पन्दितवती शङ्कते शङ्कितवान् शङ्कितवती लज्जते लज्जितवान् लज्जितवती कम्पते कंपितवान् कंपितवती ईक्षते ईक्षितवान् ईक्षितवती प्रकाशते प्रकाशितवान् प्रकाशितवती शेते शयितवान् शयितवती दत्ते दत्तवान् दत्तवती कुरुते कृतवान् कृतवती प्रार्थयते प्रार्थितवान् प्रार्थितवती केषाञ्चित् धातूनां रूपाणि सावधानतया द्रष्टव्यानि सहते सोढवान् सोढवती मोदते मुदितवान् मुदितवती लभते लब्धवान् लब्धवती खिद्यते खिन्नवान् खिन्नवती भुङ्क्ते भुक्तवान् भुक्तवती उपयुङ्क्ते उपयुक्तवान् उपयुक्तवती उत्तमपुरुषे एकवचने बहुवचने च एतानि एव रूपाणि लिङ्गभेदः तु भवति तद्यथा पुल्लिङ्गे वर्धितवान् वर्धितवन्तः शोभितवान् शोभितवन्तः पलायितवान् पलायितवन्तः मुदितवान् मुदितवन्तः स्त्रीलिङ्गे वर्धितवती वर्धितवत्यः डयितवती डयितवत्यः लब्धवती लब्धवत्यः खिन्नवती खिन्नवत्यः इदानीं वयम् अग्रिमम् एकम् अभ्यासं कुर्मः लङ्लकारवाक्यानि क्तवतु प्रत्ययं योजयित्वा पुनः लिखन्तु यथा सः अभाषत सः भाषितवान् सा अकम्पत सा कंपितवती अहम् अवन्दे अहं वन्दितवान् ते अमोदन्त ते मुदितवन्तः वयम् अभाषामहि वयं भाषितवत्यः ताः अलज्जन्त ताः लज्जितवत्यः एषः अशङ्कत एषः शङ्कितवान् अहम् असहे अहं सोढवती एताः अशोभन्त एताः शोभितवत्यः भवन्तः अस्पन्दन्त भवन्तः स्पन्दितवन्तः भवती अचेष्टत भवती चेष्टितवती मित्राणि एवं वयं
भूतकालस्य सम्यक् अभ्यासं कृतवन्तः। अग्रिमे पाठे पुनः मेलिष्यामः। नमो नमः।